सच्चिदानंद विग्रह अनादिरादिर्गोविंद सर्वकारण कारणं चिंतामणि प्रकर सद्मसुकल्प वृक्ष लक्षाभितेषु सुरवीर विपालयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि वेणुत्वनन्तमरविन्ददलायताक्षं बरहावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशि रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतत्प्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगान्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं तमयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र पदसीम्न विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एको व्यसौरचयितुं जगदण्डकोटिं यश्चक्तिरस्ति जगदण्डचयानदन्तः अन्तान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यथा भाविकलियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषा सुप्तेयमेव निगमप्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसा प्रतिभाविताभिस्ताभिर्यमेव निजरूपतया कलाभिः गोलोकमेव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचरितभक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णस्वयं समभवत् परमपुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटे कोटिष्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायामि यस्य जगदण्डसतानि सूते त्रैगुण्यतद्विषयवेदवितायमानां सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सु या प्राणिनां प्रतिफलं स्वरतानुपेद्य लीलायितेन भुवनानि जगत्रजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनामिनि जगामि तवे च तस्य देवी महेश हरिधाम सुतेषु तेषु ते ते प्रभावनिचया भीताश्च येन गोविन्दमादिपुरुषं तमहं भजामि गोलोकनामिनि जगामि तवे च तस्य सृष्टिस्तुतिप्रलयसाधनशक्तिरेका चाये वयस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा तद्विकारविशेषयोगात् सञ्जायते न हि तथा पृथगस्ति हेतो यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव कशान्तरमभ्युपेद्य दीपायितेन गुणितहेतु समानधर्म यस्य
पुरुषं तमहं भजामि। यकारणान्नवजले भजति स्म योगनिद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिःश्वसितकालमतावलम्ब्य जीवन्ति लोमविरजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। बाष्पान्यतासु सकलेषु निजेषु तेज स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्मायेष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भद्वन्द्वे प्रणामसमये स गणाधिराजः विघ्नान्निहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्महीककणमाम्बुमरुद्दिजस्य कालस्तथात्मनसीति जगत्त्रयानि यस्माद्भवन्ति विभवन्ति विशन्ति यञ्च गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेषु सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेष तेज यस्माद्भवन्ति गोविन्दमादिपुरुषं तमहं भजामि। धर्मोत्थपापनिचयाश्रितयास्तपांसि ब्रह्मादिकी